नमस्ते महामाये श्रीपीठे सुरपूजिते गदाहस्ते महालक्ष्मी नमोस्तुते। नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते। ते ॐ देवसखाय नमो नमः ॐ शिक्लिताय नमो नमः ॐ आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः ॐ श्रीप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ मानुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः ॐ वल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः ॐ तिरुसे नमो नमः ॐ दमकाय नमो नमः ॐ सलिलाय नमो नमः बुबुलाय नमो नमः भूं पुरटकाय नमो नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते गदाहस्ते, महालक्ष्मी नमोस्तुते. नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते. ते ॐ देवसखाय नमो नमः ॐ चिक्लिताय नमो नमः ॐ आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः ॐ श्रीप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ अनुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः ॐ वल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः ॐ गिरसे नमो नमः ॐ दमकाय नमो नमः ॐ सलिलाय नमो नमः गुलाय नमो नमः नमो नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते हस्ते महालक्ष्मी नमो सुते नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते ते ॐ देवसखाय नमो नमः ॐ चिक्लिताय नमो नमः आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः त्रिप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ अनुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः ॐ वल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः ॐ नमो नमः ॐ सलिलाय नमो नमः ॐ गुबुलाय नमो नमः ॐ कुर्तकाय नमो नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते गदाहस्ते महालक्ष्मी नमोस्तु नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते ॐ देवसखाय नमो नमः ॐ शिक्लिताय नमो नमः ॐ आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः ॐ श्रीप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ अनुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः मल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः ॐ निरसे नमो नमः दमकाय नमो नमः ॐ सलिलाय नमो नमः ॐ गुगुलाय नमो नमः ॐ कुर्टकाय नमो नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्कचक्रगराहस्ते महालक्ष्मी नमोस्तु नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते ते ॐ देवसखाय नमो नमः ॐ चिक्लिताय नमो नमः आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः ॐ श्रिप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ मानुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः ॐ वल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः ॐ तिरसे नमो नमः ॐ दमकाय नमो नमः ॐ सलिलाय नमो नमः ॐ गुकुलाय नमो नमः ॐ नमो नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमो नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते ॐ देवसखाय नमो नमः ॐ चिक्लिताय नमो नमः आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः ॐ श्रीप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ अनुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः ॐ वल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः नमो नमः दमकाय नमो नमः ॐ ॐ ॐ ॐ ॐ ं नमो नमः ॐ दुबलाय नमो नमः ॐ ॐ नमो नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते गदाहस्ते महालक्ष्मी नमोस्तुते। नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते ॐ देवसखाय नमो नमः ॐ शिक्लिताय नमो नमः ॐ आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः ॐ श्रीप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ अनुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः ॐ वल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः ॐ दिलसे नमो नमः ॐ दमकाय नमो नमः ॐ सलिलाय नमो नमः य नमो नमः नमो नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्कचक्रगदाहस्ते महालक्ष्मी नमो सुते नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते ॐ देवसखाय नमो नमः ॐ चिक्लिताय नमो नमः आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः ॐ श्रीप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ अनुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः ॐ वल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः नमो नमः दमकाय नमो नमः ॐ सलिलाय नमो नमः ॐ दुबुलाय नमो नमः ॐ ॐ नमो नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्करचक्रगराहस्ते महालक्ष्मी नमोस्तु नमस्ते गरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते ॐ देवसखाय नमो नमः ॐ शिक्लिताय नमो नमः ॐ आनन्दाय नमो नमः ॐ गर्दमाय नमो नमः ॐ श्रीप्रदाय नमो नमः ॐ जातवेदाय नमो नमः ॐ अनुरागाय नमो नमः ॐ समदाय नमो नमः ॐ विजयाय नमो नमः ॐ वल्लभाय नमो नमः ॐ मदाय नमो नमः ॐ हर्षाय नमो नमः ॐ बलाय नमो नमः ॐ दिलसे नमो नमः ॐ दमकाय नमो नमः ॐ सलिलाय नमो नमः बुलाय नमो नमः ंकुर्टकाय नमो नमः